शिवरक्षास्तोत्र चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरी विनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षा पठेन्नरः गंगाधर शिरः पातु बालमर्धेन्दुशेखरः नयने मदनध्वंसि कर्णौ सर्पविभूषण घ्राणं पातु पुरारातिर्मुखं पातु जगत्पतिः जिह्वा वागीश्वरः पातु कन्धररांशितिकन्धरः श्रीकण्ठः पातु मे कण्ठं सकन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्रजिनाम्बरः शक्तिनी पातु दीनार्तशरणागतवत्सलः गुरु महेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता बुल्फुल्गतुनाधिपः चरणौ करुणासिन्धु सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षाय सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् गृहभूतपिशाचाश्चाद्यास्त्रैलोक्ये विचरन्ति ये दूराद् आशु पलायन्ते शिवनामाभिरक्षणात् अभयं कर्णमेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणस्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा विथत् इति श्री शिवरक्षास्तोत्रम्